हरिः ॐ मा नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्नवाशन्तमया गिरिशन्ताभिचाकशीः जामिखुङ्गिरिशन्तहस्ते बिभर्ह्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मग् सुमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखक अहिंश्च सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यो धराचीः परासुवा असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनक्को रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुहेड ईमहे असौजो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपा अदृश्रन्नदृश्रन्नुदहार्जः सदृष्टो मृडयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्त्न्योर्ज्याम्म जाश्च ते हस्त इखवः पराता भगवो वप विज्यन् धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा परिते धन्वनो हेतिरसमान् वृणक्तुविषवतः अथो ज इखुधिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्ट्वग्गो सहस्राक्षसते खुधे निशीर्ज शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्भकं मान उक्षन्तमुत मान उक्षितं मानोऽवधीः पितरं मोत मातरं मानः प्रियास्तन्वोर्ध्वरीरिखः मानस्तोके तनये मान आयुखि मानो गोखुमानो अश्वेखुरीरिखः मानो वीरान् रुद्रभामिनो बधीरेह विक्ष्मन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः षट्पिञ्जराय त्विखीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्लुषाय व्याधिनेन्नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नाय तया धावते सत्त्वानां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इखुधिमते तस्कराणां पतये नमो नमः श्रीकायिभ्यो जिघागुसद्भ्यो मुष्णतां पतये नमो नमो सीमद्भ्यो नक्तञ्जरद्भ्यो विक्रन्तानां पतये नमः
नम उष्णीक्षिणे गिरिचराय कुलुञ्चानां पतये नमो नम इखुमध्यो धन्वायेभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्योऽस्यभ्यश्च वो नमो नमो विसृजद्भ्यो विद्यभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमोऽश्वेभ्यो श्वपतिभ्यश्च वो नमो नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः श्वनिभ्यो मृगयुभ्यश्च वो नमो नमः श्वभ्यः श्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्पाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीढुष्टमाय चेखुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च बर्खीयसे च नमो वृद्धाय च सवृद्धे च नमो ग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्र्याय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमो उर्वर्जाय च खल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुखेनाय च शूरथाय च नमः शूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो तुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निखंगिणे चे खुधिमते च नमस्तीक्ष्णे खवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वीध्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्क्ष्याय च वर्क्ष्याय च नमो वात्याय च रेक्ष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नम उग्राय च भीमाय च नमोऽग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः शक्त्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः किग्गुंशिलाय च क्षयणाय च नमः कप्रदिने च पुलस्तये च नम इरण्याय च प्रपथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेष्ट्याय च नमो हृदज्जाय च निवेक्त्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुक्ष्याय च हरित्याय च नमः
वाग्मुसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नम ऊर्ध्याय च सूर्व्याय च नमः पर्णाय च पर्णशदाय च नम उद्गुरमानाय च भिघ्नते च नम आखिदते च प्रखिदते च नम इखुकृद्भ्यो धनुष्कृद्भ्यश्च वो नमो नमो वः किरीकेभ्यो देवानाग्मुहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नम आनिर्हतेभ्यः द्रापे अन्धस्पते दरिद्रनीललोहित आसां प्रजानामेखां पशूनां माभिर्मारुङ्मोचनः किञ्चन ममत इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतीः यथा शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवा तनूः शिवा विश्वाहा भेखजी शिवारुतस्य भेखजीतया नो मृडजीवसे परिनो रुद्रस्य हेतुब्रनक्तु परित्वेखस्य दुर्मतिरघायोः अवस्थिरा मघव्यभ्यस्तनह्वमीढ्वस्तोकायतनयाय मृड मीढुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसा न आचर विनाकं बिभ्रदागहि विकिरुद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुंहेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रशो बाह्वोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि असङ्ख्याता सहस्राणि जे रुद्रा अधिभूम्याम् ते खाग्मुसहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि ते खाग्मुसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठादिवग्मुरुद्रा उपश्रिताः ते खाग्मुसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः शर्वा अधः क्षमाचराः ते खाग्मुसहस्रयोजने वधन्वानि तन्मसि ये वृक्षे खुशक्पिञ्जरा नीलग्रीवाब्बिलोहिताः ते खाग्मुसहस्रयोजने वधन्वानि तन्मसि ये भूतानामधिपतयो विशिखासः कपर्दिनः ते खाग्मुसहस्रयोजने वधन्वानि तन्मसि ये पथां पथिरक्षय ईलवृदा आयुर्जुधः ते खाग्मुसहस्रयोजने वधन्वानि तन्मसि ये तीर्थानि प्रचरन्ति स्रकाहस्तानि खङ्गिणः ते खाग्मुसहस्रयोजने वधन्वानि तन्मसि येन्ने खुब्बिविध्यन्ति पात्रे खुपिबतो जनान्न ते खाग्मुसहस्रयोजने वधन्वानि तन्मसि य एतावन्तश्च भूयाग्मुसश्च दिशो रुद्राद्वितस्थिरे ते खाग्मुसहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिवि जे खाम्बरे खमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो गन्तु ते नो मृडयन्तु ते जन्विक्ष्मोजश्च नोद्वेष्टितमे खाञ्जं भेदद्मः नमोऽस्तु रुद्रेभ्यो जेऽन्तरिक्षे जे खाम्बात इखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो गन्तु ते नो मृडयन्तु ते जन्विक्ष्मोजश्च नोद्वेष्टितमे खाञ्जं भेदद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्याञ्जे खामन्नमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो गन्तु ते नो मृडयन्तु ते जन्विक्ष्मोजश्च नोद्वेष्टितमे खाञ्जं भेदद्मः।